सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। नहीं, आप ये जो जलाइए, आप दिया आप पकड़ लीजिए, कलश पकड़ लीजिए आप। हाँ, आप दिया जलाइए माचिस जलाई। ॐ हरि ॐ। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नश्चारुषो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु बृहदश्वा मरुतः कृषिमाधरः शुभञ्जावानो विदथे सुरमयः अग्निदिवामनवः शूरशशो विश्वे नो देव अवशागमन्यः। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यशेमहि देवहितं यदायुः। शतमिन्द्र शरदो अन्ति देवानिष्कारिशक्रारशरशतनूनां मापुराशो यदविदरो भवन्ति मानो मध्याधीर्गदाधुरन्त्योः अदतिदूर अदतिरन्तरिक्षमदतिर्माता च पिता च पुत्रः विश्वे नो देवा अदतिः पञ्चजना अदति जाति अदितं माद्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यतो यतः शमीहसे ततो नो अभयं कुरु, शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव शवतदुरितानि पराशिव यद्भद्रं तन्न आशिवः। गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वशोऽहम जानि गधमां त्वजासि गधं मा अम्बे अम्बिके मालिके नमानयति कसनः शिवदिकां काम्बीलवासिनीमहं स्वस्ति। महागणाधिपतये नमः। ॐ श्रीभ्यो नमो नमः। दीपज्योति ब्रह्म दीपज्योतिनाथरं दीपभरमेवापं पूजाय शुभं भवति कल्याणम् आरोग्यं धन सम्पदां शत्रुबुद्धिविनाशाय पूजा नमोस्तुते। दीपनारायणाय नमो नमः। अब कलश को ऊपर किए भैया, आवाज आ गया। चलिए, मुझे एक सर महाराज जी चलाओ इसको, एक साइड में इसको चलाओ, दिया जलाओ, ये जलाओ। ॐ दीपज्योति ब्रह्म दीपज्योतिनाथरं दीपहरमेवापं पूजादेवनस्ते शुभं भवति कल्याणम् आरोग्यं धन्यमदां शत्रुबुद्धिविनाशाय पूजादेवनस्ते दीपनारायणाय नमो नमः। परमशान्तिरूपेण नमो नमः। दीपज्योतिभ्यो नमो नमः। दीपनारायणाय नमो नमः। दीपज्योति ब्रह्म दीपज्योतिनाथरं दीपहरमेवापं पूजादेवनस्ते शुभं भवति कल्याणम् आरोग्यं धन्यमदां शत्रुबुद्धिविनाशाय पूजादेवनस्ते। ॐ हरि ॐ। ॐ हरि ॐ। ॐ मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनो हरिः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नाशदेशाय मङ्गलः। ॐ श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण लक्ष्मी नारायण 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 लक्ष्मी नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण बद्रीनारायण नारायण नारायण श्रीमन्नारायण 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 नारायण श्रीमन्नारायण नारायण नारायण लक्ष्मी नारायण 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 लक्ष्मी नारायण नारायण नारायण। हो गया जी। ते स्वस्ति बनाइए थोड़ा सा।